संविदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संविदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संविदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संविदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तदेव्यै नमो नमः चितिरूपेण या कृष्णामेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः सुतासुरै पूर्वमभीष्टसन्त्रया तथा सुरेन्द्रेण दिने सुसेविता करोतु साना शुभहेतरीश्वरी शुभानि वददान्नपि हन्तु चापदा या साम्प्रतं चौद्गतदैत्यतापितै रश्माभिरीशा चसुरैर्नमस्यते या च स्मृताता क्षणमेव हन्तिना सर्वापदो वा किदिनं ब्रह्मूर्तिभिः देवी तं जगदम्बा अर्पणमस्तु ऐं ह्रीं क्लीं चामुण्डाय विजय ह्रूं क्लीं जूं सः ज्वालय कालय प्रज्वल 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 ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वाला